नारायणीं ध्यानसोऽङ्गल् अगजानन पद्मार्कं गजाननमगनिशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे श्रीमहागणपतये नमः। गुरवे सर्वलोकानां विसृजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यं नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे श्री हयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं हरिष्यामि सिद्धिर्भवतु मे सदा श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्ज सम्भावितललाटकं हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं வெற்றிவேல் முருகனுக்கு அரோகரா. பூதநாத சதானந்த சர்வபூததயாபர ரக்ஷ ரக்ஷ பகபாகோ சாஸ்திரே துப்பியம் நமோ நமக. சுவாமியே சரணமையப்பா. கோமலம் கூஜயன் வேணும் சாமலோயம் குமாரக வேத வேத்யம் பரபிரம்ம பாசதாம் புரதோ மம. सायङ्काले वनाते कुसुमितसमये चैकते चन्द्रिकायां त्रैलोक्य आकर्षणाङ्गं सुरवरगणिका मोहनाभाङ्गमूर्तिं सेव्यं शृङ्गारभावैः नवरसपरिदैः गोपकन्यासहस्रैः वन्देकं रासकेलीरतम् अधिसुभगं पच्यगोपालकृष्णम् आनीलक्षणकेशं ज्वलितमकर सत्कुण्डलं मन्दकासं सेन्तात्रं कौस्तुभश्री परिगदवन मालोरुगाराभिरामं श्रीवत्साङ्गं सुभागं मृदुलसुतुरं काञ्चनच्छायशैलं चारुक्निक्रोधुम् अम्बोरुगललितपदं भावयेगं भवन्तम्। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। मोक्षाप्ति सारनर भागवदाद्यमग्नो नारायणीय नवनीतम् अहो हृदित्वा मायामवयौः परिदप्त जनाय योधात् नारायण अवनिसुराय नमोऽस्तु तस्मै। गंगा गीता च गायत्र्यपि स तुलसिका गोपिका चन्दनं तत् चालक्रामाभिभूजा परिपुरिसदयतै एकादेशि नाम वर्णाग वेदान्यष्टाभ्ययत्यानयि कलिसमयि त्वत्प्रसादप्रवृत्या शिभ्रं मुक्तिप्रदादिन्य पितरुर्हृषयत् तेजुमां सज्जयेत। सान्द्रानन्द अवबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसद सहस्रेण निर्भाष्यमाणम् अस्पष्टं दृष्टमात्रे पुनरुरु पुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत्पादि साक्षात् गुरुभवनपुरे कन्दभाग्यं जनाना। श्रीहरये नमः। करुणासमुद्रं राधा सगायम् अधिसुन्दरम् अन्धकासं वादालये समनिसं कृति भावयामि। इन्द्रद्युम्नं पाण्ड्यखण्डाधिराज द्वद्भक्तात्मा चन्तनात्रौ कदाचित् द्वत्सवेव्यां मग्नधीरालुलोके नैवाकस्यं प्राप्तमादित्यकामम् कुम्भोद्बोधिसंवृतक्रोधभारः सप्तात्माध्वम् अस्ति भूयं भजेति सप्तैत्वातैनं प्रत्यकाशो विलोपे अस्तीन्द्रत्वं दत्संवृतिव्यक्तिधन्यम् दुक्ताम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूतभोऽयं वसाभि सर्वाञ्जन्योन्नत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्तेम्न दिश्य देशस्य शक्त्या सोऽयं केतानप्रजानत् कदाचित् शैलप्रान्ते कर्मतान्तः सरस्यां यूदैः सार्धं द्वत्प्राणो नोऽपि रेमे हूगोस्तावद्देवलस्याभिशापात् ग्रागुबोधस्तज्जले वर्तमानः जग्रैहैहम् अस्तिनं पाददेशे
शान्त्यार्थं यच्छ्रान्तिदोषि स्वाकानां तत्सेवया वैभवात् दुर्निरोधं यत् युत्तन्तं दंवत्सराणां सहस्रं प्राप्ते काले द्वत्पते काकर्यसिद्ध्यै न क्राक्रान्तम् अस्ति वर्यं व्यर्धास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्वैक्षिप्तकै पुण्डरीकै समर्चन् पूर्वाप्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वकादीन् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्राह्मे शैत्यर्नागं इत्यप्रयाते सर्वात्मा द्वं पूरिकारुण्यवेगात् दार्यक्षरूढप्रोक्षितो भूपुरस्तात् अस्तीन्द्रं दम् हस्तपद्मेन धृत्वा चक्रेण द्वं नक्रवर्यं व्यतारि गन्धर्ववेस्मिन् मुक्तसाभे सगस्ति द्वत्सारूप्यं प्राप्यतेति पयते स्म एतद्वृत्तं द्वाञ्चमाञ्च प्रयेकेयेव कायेत् सोऽयं भूयेस श्रेयेस स्यायत् इत्युक्त्वैनं तेन सार्धं कतस्त्वं दिश्यन्यं विष्णो बाहि वातालयेस श्रीहरये नमः मध्योद्भवे भवैलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानं शङ्कर्षणात्मकम् अधीश्वर संश्रये त्वां पत्राश्वनामक इलावृतपूर्ववर्षे पत्रश्रवोऽपि ऋषिभिः परिणूयमानं कल्पान्तकूटनिगमोत्तरणप्रवीणं त्यात्यामि देव हयशीर्षधनुं भवन्तम् न्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्ततवलाकृतिं एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवान्दम् वर्षे प्रदीनि ललितात्मनि केतुमाले लीलाविशेषललितस्मित शोभनाङ्गं लक्ष्म्या प्रजापतिशुदैश्च निषेव्यमानं तस्या प्रियाय त्रिदक्काम तनुं भजे त्वां रम्ये युधीषि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमानं भक्तैकवत्सलं नमस्तर कृत्तुबान्धं मत्याकृतिं भुवननाद भजे भवन्तं वर्षे हिरण्मय समाह्वयम् औतराहम् आसीनम् अतृदे कर्मट कामटाङ्गं संसेवदे पितृगणप्रवैरोर्य मायं तं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु गुरुषु प्रियया धन्या संसेविदो महिदमन्त्रनुदिप्रभेदैः दंष्ट्राग्र गृष्टगणभृष्टकरिष्टवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेविदो हनुमता दृढभक्तिभाजा सीताभिराम परमात्पुतरूपशाली रामात्मक परिलसन् परिपाहि विष्णो श्रीनारदे सह भारतखण्डमुख्ये त्वं साङ्ख्ययोगनुदिभिः समुभास्यमानः आकल्पकालमिक साधुजनाभिरक्षि नारायणो नरसग परिपाहि भूमन् प्लाशेर्क रूप मयि शाल्मल इन्तुरूपं त्वबि भजन्ति कुशनामदि वह्निरूपं क्रौञ्चेम्बु रूपमत वायुमयञ्ज साहे त्वां ब्रह्मरूपम् अयि पुष्कर नाम्नि लोकाः सर्वै त्रिवादिपि कुडुप्रकरैकरैश्च पुच्चारिकेषु वयवेष्वपि कल्पमानैः त्वं शिंशु मारवपुषा महदामुपास्य सन्ध्यासुरुन्दि नरकं मम सिन्धुषारशायिन् पादालमूलपुविशेषधनुं भवन्दं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भजित भुजगाङ्गनाभिः तुष्टं भजे करकदान् गुरुकेहदाद श्रीहरे नमः अजामिलो नाम महीशुरपुरा शरन् विभो धर्मपदान् गृहाश्रमे पुरोर्किराकाननमेत्य दृष्टवानो श्रोतृष्टशीलां कुलटां मदाकुलां स्वतः प्रशन्तोऽपि तदा हृदाशयः स्वधर्ममुत्तृष्टु जयतया शमारमन्नो
अधर्मकारी दशमी पवन् पुनः तदौ पवन्नाम युधेषु ते रतिं संवृत्य यमराज किङ्करानु भयङ्करान् तीरिन्नभिलक्ष्यन् पिया पुरा मनाक् स्वत्तस्मृतिवासनाबलात् जुहावनारायण नामकं शुदं दुराशयस्यापि तदाश निर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरो विपेदो भवदीयपार्षदाः चतुर्भुजापीदपडा मनोहराः अमुं च शम्भस्य विकर्षदोपडानो विमुच्यत इति आरुरुदुर्पलातमी निवारितास्ते च भवन्यैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते हृदे विपोतण्डनमस्ति पण्डिताः नानिष्कृति किं विदिता भवतृषाम् इति प्रभो त्वत्पुरुषा पवाशिरे श्रुतिस्मृतिभ्यां निहिता व्रतादयः पुनन्ति पापं नलुनन्ति वासनाम् अनन्तशेवोतो निकृतदि त्वयिम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिकृता यथा ग्रही नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषा बभाषिरे ऋनाम पुत्याभिमून्तकीर्तनं तत्यकौहान् महिमाशतातृषः यदा अग्निरेदांशि यदा औषधं कदानु इति प्रभो त्वत्पुरुषा बभाषिरे गिरिवीर्याम्यपडैरपाश्रुते भवत्पदमे तिरो भवत्मृदं कञ्जकालं कालमासरन्नो भवत्पदं प्रापि भवत्पडैरशौ प्रतिङ्ककारवेदनशङ्कितो यमः त्वदङ्गपक्षेषु न त्वं यदा त्वहि चक्षुज्जगै शदेव वातालय नाद पाहि मां श्रीहरे साचेतसस्तु भगवन्नपरोऽपि दक्षः स्वस्तेवनं व्यदितसर्गविवृद्धिकामः आविर्बभूवि दत्ता लसदश्च बाहुः तस्मै वरं ददति तां च मधुमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं शक्तो त्वमस्त्व ऋषिरनुग्रहमेव मेने षष्ट्या तदो दुहितृभिः सुहृजुत कुलौघान् दौहित्रसूनुरधतस्य स विश्वरूपः तत्सोत्रवर्मकमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरग्नरसप्रभावात् लब्ध्वैकपुत्रमद तत्र हते सपत्नी सङ्कैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममर्धरसादयालुः सम्प्राप्य तामधुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्वक्त्वा त्वदर्चमवि विदौ नृपतिं नियक्ता स्तोत्रं च मन्त्रमपि नारददोतलब्ध्वा तोपायशे वपुषो ननु ते तपस्यन् विद्याधराधिपतितां हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभ्रिप्रसन्नो दत्त्वा आत्मतत्त्वमनुगृह्य तिरोददात् त्वद्भक्तमौलीरदसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमान भुवनेषु कामं सङ्खायं ननुघ्नघनं तव सुन्दरीभिः संज्ञातिरेकरहितो ललितं चचार अत्यन्तसङ्घवियलाय भवत्प्रणुन्नो नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमज्ञजारिं तं शङ्करं परिहसन्नमयाभिषेपे निःसम्भ्रमस्तमस्त्वयमयाचितशापमोक्षो
वृत्तासुरत्वमुपगम्य सुरेन्द्रयोगी भक्त्या आत्मतत्त्वकथनैः समरे विचित्रं शत्रोरतिभ्रममापास्य गतः पदं ते त्वत्सेवनेन दितिरन्ध्रवदोद्यतापि त्रापत्रुतेन सुरेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयोऽपि शुभदैव भवन्निषेवा तत्त्वादृशस्त्व मम मां पवनालयेशे एष श्रीहरये नमः। हिरण्याक्षे पौत्रीप्रभ बभुषा देव भवता हतिशोकक्रोधक्लबितधृतिरेदस्य सहजः हिरण्यप्रारम्भकसिभु अमराराधिसदसि प्रद्दिग्मादेन तव किल वदातं मधुरिभो विदाधारं घोरं स खलु तपसित्वा न चिद्रतः पुरच्छाक्षात् कुर्वन् सुरनरमृगात्यैरनिधनं वरं लब्ध्वा दृप्तजगदिय भवन्नायकमिदं परीक्षुनिन्दात् अहरदिमं द्वामकणयन् निहन्तुं त्वां भूय तव पदमवाप्तस्य चरिभो बहिर्दृष्टे अन्तर्तदितहृदये सूक्ष्मबभुषा स्तराभि अखिल भुवन्नान्दे च मृगयन् पियायादं मत्वा स खलु जिदकाशी निबभृदे तदोऽस्य प्रह्लाद जमनी सुधो कर्पवसदौ मुनेर्वीणाबाणे अधिगत भवद्भक्तिमहिमा स वै जाद्यो सुशिरभिसमेत्य द्वैरदी कतस्त्वद्भक्तानां वरद परमा उदाहरणदां सुरारीणां हास्यं तव शरणदास्यं निजसुदे स दृष्ट्वा दुष्टात्मा गुरुभिरसि शिशिरसिरमं गुरुप्रोक्तं चासौ इदमिदम् अभद्राय दृढमिति अभाकुर्वन् सर्वं तव शरणभक्त्यैव बभृते अदिदेषु श्रेष्ठं किमिति परिपृष्टे तदनये भवद्भक्तिं वर्याम् अभिकथपर्याकुलत्रुदि गुरुभ्यो रोषित्वा सहजमधिरस्येत्यभिविदन् वदो भायानस्मिन् वदनुद भवत्पादशरणे सशूलैरावित्त सुबहुमदितो दिग्जनैकनैः महासर्पैर्दष्टोऽभि अननकरोह विदुदः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो द्वयि नस्तात् मत्वात् किमपि न पीडामभजदः ततशङ्काविष्ट स पुनरदि दुष्टोऽस्य जनः गुरुभ्या तक्तेः किल वरुणभाषैः समरुणत् कुरोच्चासिन्नित्य स पुनरगान् दैत्यदनयान् भवद्भक्तेस्त्वं परमभिविन्द्या नमशिषत् पिता शृण्वन् बालप्रमखिलं स्तुतिपरं रुषान् प्राहैनं कुलहदहस्ते बलमिति बलं मे वैकुण्ठ तव सकजां साभिबसबलं स एव त्रैलोक्यं सकलमिति तीरोऽयमगदीत् हरे क्वासौ सकलजगदात्मा हरिरिति प्रेन्दे स्तम्भं सलितकरवालो दिदिसुदः अतः पश्चात् विष्णो न हि वदितु मीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् भवनपुरवासिन् मृडय माम् स्तम्भे कट्यदो हिरण्यकशिपो कर्णो समासूर्णयन् आगूर्णजङ्गदण्डगुण्डगुगरो कोरस्तवा पुत्रव हृद्वायं किल दैत्यराजहृदये पूर्वं कदाप्यहृदं कम्बा कश्चन सम्बपादसलितोऽभ्यम् अम्बोजपूर्वविष्टरात् दैत्ये दीक्षो विसृष्टचक्षुषी महा संरम्भिणी सम्बत सम्भूतं न मृगात्मकं न मनुज कारं बभुस्ते विभो किं भीषणमेतत्पूतम् इति व्युत्प्रान्त सिद्धेशुरे विस्फुज्य दव लोक क्ररोम विकस वशम सामाजृम्भता तप्त स्वर्ण घूर्णतति रुक्षक्षन् सडाकेसरा प्रोत्कम्ब प्रणिकुम्भ ताम्बरमहो जीयात वेदं बभू व्यक्ता व्याप्त महादरिशगमुखं कट्क्रोगवल्गनमग जिह्वानिर्मग दृश्यून्यमाना सुमाह दंष्ट्रायुकोटामरम् उत्सबत वलिभंग भीषणहनुं ह्रस्वस्त विभुस्तवियस्तर क्लीवं बीवरदोष अदोत्कदानः क्रूरारं सूल्बनं
व्योमोल्लङ्घिकनागनोपमहन कृत्वा न निर्तापित स्पर्तालु प्रकरं नमामि भवद तन्नारसिंहं बभू नूनं विष्णुरयं निघन्मुति प्राम्यत् कदा भीषणम् दैत्येन्द्रं समुभात्रवन् तमद्रुता दोर्भ्यां पृदुभ्यां ममुं वीरो निर्गलितोत खड्ग बलहो गृहन् विचित्र श्रमान् व्यावृण्वन् पुनरापपादपुवन क्रोशतयम् द्वामः काम्यन्तं तीतिजातमं पुनरभि प्रोत्सृग्य दोर्भ्यां जवात् द्वारे दोरुयुगनिपात्य नगरान् व्युत्काय वसो भुवि निर्बिन्दन् नदिगर्भ निर्भागरलन् रक्ताम्बुभक्तोत्सवं बायामुदैरो बहुर्जग संहारि सिंहारवान् त्यक्त्वा तं हातामाशु रक्तहलहरि सिक्तोन्नमद्वर्षमणि प्रत्युबत्य समस्तदैत्यपडलिं साहत्यमाने द्वयि प्राम्यत् भूमि विगम्बिताम्बुदिकुलं व्यालोलशैलोत्करं प्रोत्सर्बत्स सरासरमहो दुःखतामवस्थां ततो धावन् मांस वबुषं होरान्त्रमालाधरं द्वामध्ये सभमित्तरोषं मुसितं दुर्वारगुर्वारम् अभ्येतुं नाससागा भुवने दूरे स्थिता पिरवः सर्वे विञ्च वासवमुगा प्रत्येकमस्तो सदा भूयोऽप्य सदा रोषताम्नि भवति प्रग्मान्यया बालक प्रह्लादे वदयोर्नमत्यभये बभये कारुण्यपारागुल शान्तस्त्वं सारमस्य मूर्तिनि समता स्तोत्रैरदोत्कयात दर्शकमाति योभिस्तेनितवरं लोगाय चानुग्रगम् एवं नाडितरौद्रचेष्टित विभो श्रीतापनाय नियापित हृद्यन्दस्फुटकीत सर्वं महिमन् नत्यन्त सुकृदाकृते तत्ताङ्गृङ्गिलोत्तरं पुनरः कस्त्वां परो लङ्घ्यते प्रह्लादप्रिय मरुत्पुरपते सर्वमयात् पाहि माम् भक्तप्रिया मरुत्पुरपते सर्वमयात् पाहि माम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतो मुगं निरुञ्चिं भीषणं पत्रं नमाम्यहम् दुर्वासासुरवनिदाप्य दिव्यमाल्यं चक्राय स्वयमुपताय तत्र भूयः नागेन्द्रप्रमृदिदेशसाभचक्रं कक्षान्तिस्त्वदिधरदेवदां स जानां सानेप प्रदिदजरेद निर्जरेन्द्रे देवेष्वभ्यसुरजिदेषु निर्भरेषु सर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाण प्रभव समं भवन्तमाहुः ब्रह्मात्यै सुदमहिमाचिरं तदानीं प्रादुष्यन् वरदपुरपरेण ताम्ना हे देवातिरिजकुलैर्विदाय सन्धिं पीयूषं परिमदतेदिपर्यसास्त्वं सन्तानं कृतवति तानैव सुरौगे मन्दानं नयति मदेन मन्दरात्रिं पृष्ठेऽस्मिन् पदरमिवोत्वहन् गगेन्द्रे सत्यस्त्वं विनिहितवान् भयभयोदौ आदाय त्रुदमदवासुकिं वरत्रां पादोदौ विनिहित सर्वबीजजाले प्रारब्धे मदनविधौ सुरासुरैस्तैर्व्याजात्वं भुजगमुखे करोऽसुरारिन् क्षुब्धात्रौ सुभितजलोदरे तदानीं
दुग्धाप्तौ गुरुधर परोदे निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषै प्राणैषि कमडतनुं कडोरपृष्ठां वज्रादिस्थिरधर कर्परेण विष्णो विस्तारान् परिगतलक्षयोजनेन अम्बोधे गुगरगदेन वर्ष्मणा त्वं निर्मग्नं स्थितरनादमुन्निनेद उन्मग्ने जडिति तदा तारधरेन्द्रे निर्मेदुर्दृढमिग सम्मदेन सर्वे आविश्य त्विदयकनेभिः सर्वराजे वैवश्यं परिसमयन्न विवृन्दात् उत्तामप्रमणजवोत्नमत्किरीन्द्र न्यस्तैकस्थिरधरहस्तपङ्कजं त्वाम् अप्रान्ते विधिगिरिसदाय प्रमोदात् उत्प्रान्ता नुनुवुरुपात पुष्पवर्षा दैत्यौके भुजगमुखानिलेन दत्ते तेनैव त्रिसकुलेऽपि किञ्चिदाते कारुण्यात् तव किल देववारिवाः प्रावर्षन्नमकनात्तनदैस सङ्गात् पुत्रां यत् बहुदिमिनग्रचक्रवाले तत्राप्तौ शिरमदितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजाः सम्राजान् स पवनपुरे सपागिरोगात् श्रीहरये नमः। तरलं तरलानलं पुरस्तात् जलतेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरितस्तन्निपपौ भवत्प्रियार्थं नम पार्वतीपदये हर हर महादेव विमदत्सुरासुरेषु जाता सुरभिस्तां ऋषिषु नियतस्त्रितामन् अयरत्नमपूतते परत्नं तुदरुश्चाप्सरसासुरेषु तानि जगदा जगदीश भवत्पराततानि कमनीय कमला बभूव देवी अमलामवलोक्य यां विलोसः कसकलोऽपि सुगृहयां बभूव लोक त्वयि दत्तहृदे तथैव देव्यै त्रिदशेन्द्रो मणिपीडिकां व्यतारी सकलो बकृताभिशेषणीयैर्ऋषयस्तां श्रुतिकीर्पिरव्यसिञ्चन् अभिषेकजलानुपाधिमुक्त त्वपाङ्कैरपूषिताङ्गवल्लीं मणिकुण्डलपीतसेलहार प्रमुखैस्ताममरातयो वपूषन् वरणास्त्रजमातृभृगङ्गनाथा तततीसा कुकुसकुम्भमन्द्यनास पदञ्चिदमञ्चुनूपुरा त्वं कलिताव्रीलविलासमाससात गिरिशत्रुघ्नादिसर्वदेवान् गुणपाजोऽप्यविमुक्तदोषलेशान् अवम्य ऋष्य सदैव सर्वरम्ये निहिता त्वय्यनयाभि दिव्यमाला गुरसादरसा ममानितैनां भुवनानां जननी मन्यपावम् पावां त्वदुरो विलसत्ततीक्षण श्री परिवृष्ट्या परिपुष्टमाश विश्वम् अधिमोहन विभ्रमाततानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदत्व मेनाम् अधिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तथा त्वं तनु तन्वन्तरी रुद्धितोऽम्बुरासे अमृतं कलसे वहन्कराभ्याम् अखिलार्तिं घरमारुतालये स श्रीहरये नमः। उत्कच्छस्तव करात् अमृतं हरत्सु दैत्ये सुदान अचराण अनुनीय देवान् सत्यस्तयोदित देव भवत्प्रभाव स्वयुत्य कलहादिविजा बभूव श्यामां वृषाभिवयसाभिधनुं ददानीं प्राप्तोऽप्सितुङ्गकुशमण्डलपङ्गुराङ्गम् पीयूषकुम्भकलकं परिमुच्य सर्वे
कृष्णाकुलापदियुस्तव रोजकुम्भे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते या देवी सर्वभूतेषु विष्णुमायेति संस्थिता नमस्तस्मै नमस्तस्मै नमो नमः कातं मृगाक्षि विभस जस्व सुतामिमाम् आरूढरागविभस अभ्यासदो मुन् विश्वस्य ते मयि पदं कुलडास्मि दैत्य इत्यालवन्नभिस्वित्वसिदानानि मोदात् सुधाकलसमेशं तदत्सु सात्वं तुष्टे सितं मम सगत्वं यदि भ्रूणा पङ्कत्रिभेदविनिवेशितदेव दैत्य लीला विलासगदिभिः समदा सुदान्तम् अस्मास्यं प्रणय नित्ये सुरेषु देशो दोषं स्मृतिश्वेश समाप्य सुधां सुरेषु त्वं भक्तलोकवचकानुजनैकमेत्य स्वर्वाणुमत्त परिवीद सुदं यलावि त्वत्तः सुधाकरणयोग्यबलं परेषु तत्त्व कदे त्वयि सुरेगलु देव्यकृणनुं घोरेतमूर्छतिरणे बलिदैत्यमाय व्यामोहिता सुरगणे त्वमिहा अगाभिरासि त्वं कालनेमिम् अदमालिमुगान् जगन्त चक्रो जगान बलिजम्बवलाल्लभाकन् शुष्कार्त दुष्टवरतेन मुसौसुनूने पेनेन नारद किरा निरुणूरणत्वं योषो वपुर्तुज मोहनमाहितान्ते कृत्वा विलोकन कुतूहलवान् महेशा भूदैः समं गिरिजया सगदपदं ते स्मृत्वा प्रवीपिदं तवबोधतिरुत्रोदा आर आराम आरामसि सगन्धुक कादलीला लोलायमान नयनां कमनीं मनोज्ञां वामेश वीक्षय विगलत्वसनां मनोभू केगादनङ्गपुरिरङ्ग समालिलिङ्गा भूयोऽपि विद्रवति मुपदाभ्य देवो वीर्यप्रमोष विकसत् परमार्थबोधः त्वन्माणिदस्तव महत्त्वमुभास देव्यै तत्तारु सस्त्वमव पादनिकेतनाद स्वामिये शरणमय्यप्पा शक्रेण संयति कदोऽपि बलिर्महात्मा शुक्रेण जीविततनु क्रतुवर्तिदोष्मा विक्रान्तिमान् भयनिलीन सुरां त्रिलोकीं चक्रे वसे स तव चक्रमुखातबीदक पुत्रार्तिदर्शनवसतदितिर्विषन्नां कङ्काशपं निजपतिं शरणं प्रबन्ना तत्पूजनं तदुततिं हि वयोवृताख्यं शाखातकहासम् असरत्वयि भक्तिपूर्णा तस्यावधौ द्वयिनिली नमते रमुष्यां श्यामश्चतुर्भुजवपु स्वयमाविरासि नम्रां च स दामिक भवत्तनयो भवेयं कोऽप्यं मदीक्षणं यदि प्रलपन्नयासि त्वं काश्यपे तपसि सन्निधत्तदादीं प्राप्तोषि कर्त्वम् अदिते प्रणुतो विधात्रा व्यासूतचक्रकडवैष्णवदिव्यरूपं सात्वादशि श्रवणपुण्यतिने भवन्तम् शिवां नवतारमूर्ति की जय पुण्याश्रमं तम् अभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले क्रददूर्यकोशे पत्वाञ्जलिं जय जयेति नुदपृतृभ्यां त्वं दक्षिणे पडुदमं वडुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौचि दण्डाजिनाक्ष वलयादिभिराक्ष्यमाणः ये दीप्यमानवभुयीश कृताग्निर्निकार्यः त्वं प्रसिता बलिकृतं प्रकृता समेतं रात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वदेव धरणीं चलयन्नयासि छत्रं परोष्मदिरनार्थमिवा ददान दण्डं च दानवजनेष् विवसन्निधोतुं कामनर्मतोत्तरतडे हयमेतशालाम् आशेदुषि द्वैरुच धवरुद्रनेत्रैः पाश्वान् किमेष दहनोऽनु सनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीदम् आशु भृगुभिर्महासभाविभूतैः त्वां रम्यरूपम् असुरकुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्यपातौ तत्तोऽयमन्वृत्र मूर्तनीतीर्थतीर्थं प्रह्लादवंसजदया क्रतुभिर्द्विजेषु विश्वासनो नुततिथिं दिदिजोऽभिलेभे तत्ते पदाम्बुगिरिशस्य सरोऽभिलाल्यं सत्वं विभो पुरपुरालय पालयेता
दैत्यतवनधूमः प्रेक्षेणा सत्वताभि त्वामाराध्यन् अजितरसयन् अञ्जलिं सञ्जगाद मन्द किन्ते सममभिलगिषं विप्रसूनोद्वदत्वं व्यक्तं भक्तं भुवनम् अवनीं वापि सर्वं प्रसोद्यो तामक्षिणां फलिकिरम् उपाकर्त्य कारुण्यपूर्णोऽपि अस्योत्सेकं समयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रय परिमितां परात्यामासितत्वं सर्वं तेहि तु निगदिते कस्य हंस्यं न वा स्यात् विश्वेस्वं मां त्रिपपतमिह किं याससे पासि सस्त्वं सर्वां भूमिं शृणु किमनुनेत् पालपन्त्वां सत्रूप्यन् यस्मां तत्पात् त्रिपतपूरी पूज्यक्ष क्षेपवदान् पञ्चत्साहमत् अधर्मन् कोऽपि कठोपसात्यै पादत्रय्या यदि न मुदित विष्टपैर्नाभिदुष्येत् युत्युक्तेऽस्मिन् वरद भवते तातु कामे ततोऽयं दैत्याचर्य तव खलु परिशान्नित् निन प्रेरणार्थं मामादेयं हरिरममिति व्यक्तमावाभाषो यसन्येवं यदि स भगवान् पूर्णाकामोऽस्मि सोऽहं शास्याम्येव श्रितमिति वदन् काव्यसप्तोऽपि दैत्यः विन्ध्यावल्या निजतयितया बाधाय तुभ्यं चित्रं चित्रं सकलमभि स प्राप्यतोय पूर्वं निसन्देहं तिथिकुलपतौ दिव्यस्तोषार्पणं तत् व्यक्तादावादे मुमुमुसुऋषय समरा पुष्पवर्षं दिव्यं रूपं तव च तदितं पश्यतां विश्वपाजाम् उच्चैरुच्चै आवृतवती धृत्य विश्वाण्डपाण्डम् तव पादाक्रमं निजपदकदं पुण्डरीकोद्भवोत्सवौ कुण्डितोहै असि सतत् अभुनात् यज्जलं विश्वलोकान् क्षेत्योत्कर्षात् सुबहुर्नन्दरुते केसरै उत्सोकस्मिन् पेरिं निघ्नं भुवनमरसत् जाम्बवान् भक्तिशाली तावद्दैत्या तवनुमतिं ऋते पन्दुपारतयुक्ताः देवोपेदै पवनुसरै सङ्गदा भङ्गमाभन् कालात्मयं वसति पुरः यत्सात् भक्षिचिता संहः किं वो युद्धैः इति पलिकरा तेदबादालमापुः पाशैर्पतं पतकपदीना दैत्यमुच्चैरवादी दैत्यीगं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ति प्रणय भगवन् इत्यगम्यं वदन्तं प्रहलादस्तं स्वगमुख पगतो मायन् अस्वित्वां तत्पोचित्यैः हितमहिं दैत्यविस्तोषि पुण्कैः लोकस्तेस्तु तिरिदिवद्विजयी वासवन् वञ्जपश्चात् मासा पूज्यं भजस पुनरितै अवनकृख्या बलिं त्वं विप्रैः सन्दानितमकवर पाहि वादालये स श्रीहरये नमः। पुरा हयग्रीवमहासुरेण षष्ठान्द्राद्योत्यतकाण्डकल्पे चित्रोन्मुखब्रह्ममुहात्रितेषु वेदेष्वधिस्व किव मत्यस्रूपं सत्यप्रदर्श्य त्रमिलाद्यबर्धुः नदी जले दर्भयदस्ततानीं कराञ्जलौ सञ्ज्वलिता कृदिः वक्तां तृषयदा कच्चन पालमीना क्षप्तं जले द्वां सहितं विलोक्य निन्येऽम्बुपात्रेण मुनिस्वेहं स्वल्भैरहो विकलञ्चीह कूडं वाभिं चरणार्चिसे विबोध्वं योगप्रभावाद् भवताञ्जनैव निधिस्तसदस्वं मुनिना भयोतिं पृष्टो मुना कल्पति तृषुषे मेनं
सप्ताहमश्वेदि वदनं सासि प्राप्ते द्वतुके देहनिमरितार परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपार वारिणि युत्कूर्माण चरणं यवद्वाम् तरां द्वाता ते सकरीमवाप्तां नौरूपिणी मारुरुगस्तथा ते तत्कम्य कम्बरेषु तेषु भुवसु तम्बुदे रविरम्बुर्महीयान् जशाकृतिं योजनलक्षणदीर्घां तथा नमुच्चैः स ते जनं त्वां निरीक्ष्य दुष्टा मुनयस्तव दुःख्या द्वतुङ्गशृङ्गे धरणीं भयन्तुः आकृष्य नौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभाहन् संस्तूयमानो नुरेण तेन ज्ञानं परञ्जोबधि चन्द्रसारिणिः कल्पातौ च सप्तमुनीन् प्रोवत् प्रस्ताप्य सत्यवरद भूमिं त्वं वैवस्वतार्घ्यम् अनुदात्तमानः क्रोधात्यः हयग्रीवमभिद्रुतो भुः स्वङ्गशृङ्गशदस्वक्षलं त्वं निपात्य दैत्यं निकमान् गृहीत्वा विरिञ्चये परिदहृदये तथा नहे प्रपञ्चनाकारत्पदे प्रभाहे श्रीहरये नमः वैवस्वताख्यमनुपुत्रनापकजात नापाकनामक नरेन्द्ररसुतों परीक्ष संस्थातवावृतमहि यतोऽपि रेमे तत्सङ्गीषु त्वयि च मग्नमना सतैव त्वत्कीर्तये सकलमेव वितत्वतोऽस्य भक्तैव देव नचिराब्धरुब्धप्रसादं येनास्य याचनमृतेऽपि विरशनार्थं चक्रं भवान् भविविततार सहस्रतारां सत्त्वादशीव्रतमोत भवदर्शनार्थं वर्षं ततो मधुवने यमुनोपकण्ठे भक्त्या समं सुममनसमगतिं वितत्वन् भुजां वितेषु विस्वरुत्पशुषष्टिहोष्ठीं तत्रादपारणतिथेदवर्षननाथ दुर्वाससास्य मुनिना भवनं प्रपेत भोक्तुं वृतश्च भोतृं वृतश्च निरुपेत परातिथेल मन्तं जकाम यमुनान नियमान् वितास्यन् राज्ञानपारणमुकुदर्शमाप्तिकेतात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तत दिव्यतृषा विचातन् क्षिप्यन् कृतो धृतडशो वितनाथ कृत्यां भोक्त्यां च तामसितां भुवनं तहिन्ति मक्रे विभीष निरुपतितपतां च कम्ये त्वद्भक्तपातमभिवीक्ष्य सुदर्शनं ते कृत्यानलं सुलभसं मुनिमन्वताद्वि दावन्ननसे शभुवनेषु पियास पश्यत् विश्वत्र सक्रमयिते कतवान् विरिञ्चं ककालचक्रमतिलङ्कयतीत्यपास्त सर्वं यसौ च भवन्तमवन्ततैव भूयो भवन्ति नीलमन्मेत्य मुनिं नमन्तं प्रोचेव भवान्नहं ऋषो ननुभक्तसास ज्ञानां तपच्च विनयास्वितमेव मान्यं याह्यं परीश पथमेव भजेति भूमन् दावत् समेत मुनिना सकृत्हितपातो राजापसृत्य भवदशमसावनौषीत् चक्रे कथा मुनिनिरतात किलासि सोष्मै त्वद्भक्तिमाकसि कृतेऽपि कृपां च संसत् राजा प्रीरीत्स मुनिमेकसमासनास्वान् सम्भोज्य साधु तं ऋषिं विसृजत् प्रसन्तं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतो भूत्यं सायुज्यमास च समां भवेन भाया श्रीहरये नमः गीर्वाणैरत्यमानादसमुगनितनं कोलेश्वरस्य शृङ्गे उद्रियामिष्टमिष्ट्वा ततुसि दशरथमा भवति पायसाख्यं तद्भुक्त्या तत्पुरन्द्रैस्वभिः विश्रूषि समं जातगर्भासु जात रामस्त्वं लक्ष्मणेन स्वयमदपरदेनापि शत्रुघ्ननाम्ना श्रीराम लक्ष्मण भरत शत्रुघ्नमूर्ति की जय राम राम
कोदण्डी कौशिकस्य क्रतुवरम् अवितं लक्ष्मणेनानूययात यादो बुधादवासा मुनितदमनो वद्वन्तसान्त्रात्मकेद प्रोणानां त्राणाय पाणे मुनिवचनफलात्याडकं पाडयित्वा लब्ध्वा अस्माशस्त्रजालं मुनिवनम् अगमो देवचित्ताश्रमाज्ञं मारीचं द्रावयित्वा मगिशिरसि चरै अन्यरच्छांसि निघ्नन् कल्यां कुर्वन्ननः नगल्यां पदिपदरज प्राप्य वैदेककेकं बिन्दानच्छान्त्रचूडं तनु अविनिसुधाम् इन्द्रामेव लब्ध्वा राज्यं प्रादिष्टादा स्वं त्रिपुरपरभिस समं प्रातृवीरैः सदारैः आरुरान्ताने रुशान्ते भृगुकुलतिलक शङ्करमय्यात्सदजेज यादे यादेस्य योध्यां सुखमिग निवचन् कान्त्या कान्तमूर्ते शत्रुघ्नेनैकाततो कथपति परदे माधुर्यादिवासं तादारप्रदो अभिषेकदमखिल गिवगत केकयादिसपुत्र्या तादो युक्ता यादकामवनज मनजवदो संयुध्य चापदारा पौराणारुध्य मार्गे गुगनिलयगत वत्सडासीरधारी नावासन्धिर्गङ्गामधिपदवि पुनस्वं भरद्वाजपरात् नद्वा तद्वाक्यखेदो अधिसुखमवच चित्रकूटे किरेन्द्रे चित्वा पुत्रातिकिन्दं कलपरदमगात् स्वर्गयादां स्वदातां दग्धो त्वामि तस्मै निततितपरदे पादुकां मेदिनीं च अत्रिं नत्वा तगत्वा वनम् अधिविपुलं तण्डकं चण्डकायं हत्वा दैत्यं विराधं सुखदिम् अकलय चारुभो चारुभङ्गिं नत्वागस्त्यं समस्तासरणिकर सभद्राकृतिं दाभचेभ्य प्रत्यश्रौषि प्रयेषुदधनोस मुनिना वैष्णवे दिव्यसावे रग्मास्त्रे साभिदत्ते पदिपुत्रो सुकृतं वीचभूयो जडायुं मोदोद्गोदो दडान्ते परिरमसे पुरा पञ्चवट्यां वधूट्या प्राप्ताया शूर्पणख्या चलत्रुदे अर्धैर्निश्य सहात्मा तां सौमित्रौ विसृज्य प्रबलदमरुचा तेन निर्लूननासां दृष्ट्वैवामृष्टदित्तं गरम् अभिपतितं दूषणं च त्रिमूर्तं व्याकिंसेरासरणाभ्युद नव्ययुध समधिकान् दक्षिणान् अक्षदोस्मा सोदर्या प्रोक्तवार्ता विवसदसमुखादिष्टमारिच माया चारङ्गं चारसाक्षा सुप्रजम् अनुगद प्रावदे प्राणगादां धन्माया कृन्त निर्यापितपवदजनां रावणस्त्वम् अकार्जिषित् देनार्दोऽपि त्वमन्त किमपि मतमता तद्वयो लोभायलाभात् भूयस्तन्वीं विसिन्त्वम् अकृतदसमुख त्वद्वधूं मत्वदेने उक्त्वा यादे जडायौ दिवमद सुकृत प्रातनो प्रेतकार्यं मृगाणां न तं कपन्तं जगन्नित सबरिं प्रेष्य पम्पातडे त्वं सम्प्राप्तो वादसूनुं प्रसमुदितमना पाहि वादालयेसे सुग्रीवमैत्रीं ततनु हनुमता दुन्दुभे कायमुच्चैः क्षिप्त्वाङ्कुष्ठेन भूय लुलवित युगपन् पत्रिणा सप्तशालान् हत्वा सुग्रीव कादोत्यम् अतुलबलं वालिनं व्याजवृत्या वर्षो वेला मनेषि विरहतरलितत्वं मताङ्काश्रमान्ते सुग्रीवेन अनुज्योक्त्या सभयमपैता यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु धृतदमदयिता मार्गनाया वनं राम सद्देशन् चाङ्कुलीयं भवनसुतकरे प्रादिशो मोतशाली मार्गे मार्गे ममार्गे कविभिरभिददा त्वत्प्रिया सप्रयासैः द्वत्वार्ता कर्णनोत्यद् करुदुरु जवसम्पाति वाक्य प्रोतीर्णार्नोतिरन्तर्नगरि जनगजां वीक्ष्य तत्त्वाङ्कुलीयम्
प्रक्षुद्योत्यानं अक्षक्षपणचरणर षोडबन्धोदशास्यं दृष्ट्वा भृष्ट्वा च लङ्कां झटिति स हनुमन् मौलीरन्तं ततौ ते श्रीहनुमन्मूर्तिक जय त्वं सुग्रीव अङ्गदादि प्रबलकपिशमु चक्रविक्रान्तभूमि चक्रो विक्रम्य वारे जलति निशचरन्द्रानुजो श्रीयमानः तत्रोक्तां शत्रुवाततां रहसि निशमयन् प्रार्थना पार्थरोष प्रायस्ताग्नेयास्त्र तेज त्रसदुदतिकिरा लप्तवान् मध्यमार्गं कीशैराशान्त्र रोपाहृतगिरिनिकरैः सेतुमादाप्ययातः यातुन्यामार्तिर्दंश्रानग शिखरिशिला शालास्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्वं समरभुवि वरं विक्रमं सग्रजेत्रा रेखानागास्त्रवत् पदगपदी करुन्मारुतैर्मोसितोऽपु सौमित्री स्वत्र शक्तिबृहृदीं कलदसु वादजानीतशलैः क्राणान् प्राणोनुपेद व्यकृणद कुश्रुति श्लाघिनीं मोहनाथम् मायाशोभेषु वैभीषण वचनहृद स्तम्भन कुम्भकर्णं सम्प्राप्तं कम्बितोर्वीतलम् अखिलचमू भक्षिणं यक्षिणोस्त्वं गृहणञ्जम्पारी सम्प्रेषित रथकवचौ रावेण नाभियुत्यन् ब्रह्मास्त्रो रेणास्य पित्तन् कलततिं नपलाम् अग्निशुद्धां प्रकृणन् देवश्रेणी व्रोजीवितसमर मृतयक्षदैरुक्षशङ्कै शङ्काभद्रा च सागं निजनगरमगा सप्रियपुष्पकेने प्रीतो दिव्याभिषेकैः अयुतसमधिकान् वत्सरान् पर्यरंसि मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमप्यहासीं सक्तूर्णेनार्दयित्वा लवणनिशिरं प्रार्थ्य शूत्रपाशं तावत् वाल्मीकिकेह कृतवचदीरुपासुत सीतासुतौ ते वाल्मीके द्वत्सुतोत्कापित मधुरकृते आज्ञया यज्ञवाडे सीतां त्वययाप्तु कामे शिशिदं न विशदसौ त्वञ्च कालार्थितोपुः हेतो सौमित्रिकादि स्वयमदसरयुमग्ननिशेष्वभृत्यैः साकं नागं प्रयात निशपदमकमो देववैकुण्ठमाद्यं सोऽयं मर्त्यावतार स्तव खलु नियतं मर्त्य शिरोक्तमेवं विश्लेषार्थिनिराग त्यजनमविभवेत् कामधर्मादिसख्या नो चेत् स्वात्मानुभूते क्वनु तव मनस विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते भवनपुरपते व्यातुनु व्याधितापान् श्रीहरये नमः समापन श्लोकम् नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् नारायण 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 सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव सान्द्रानन्दा अवबोधात्मकम् अनुगमितं कालसत्तादीप्यां निर्मुक्तं नित्यमुक्तं निगमसुधसहस्रेण निर्भाष्यमाणम् अस्पष्टं दुष्टमात्रे पुनरुरुपुरुषात्मकं
ब्रह्मतत्त्वं तत्तावत्पादिसाक्षात् गुरुभवनपुरे कन्दभाग्यं जनानां श्रीहरये नमः नारायणारति जय जगदीश हरे कृष्ण जय जगदीश हरे जय गुरुमारुतमन्दिरनाद जय गुरुमारुतमन्दिरनाद जय जगदीश हरे कृष्ण जय जगदीश हरे किङ्किणि पदकमला कृष्ण कङ्कणकरयुगला कुङ्कुम पङ्किल वक्षस्थलवर कुवलयदल नीला कृष्ण जय जगदीश हरे ततिनवनीतकरा कृष्ण दरुणी चित्तकरा दयया पालय दामोदर कर तुलसी दामदरा कृष्ण जय जगदीश हरे गोवर्धन तरुणा कृष्ण गोपीजन रमणा कोमल पल्लव सुन्दर चरण कोकिल मधुवचना कृष्ण जय जगदीश हरे नन्दकुमार हरे कृष्ण नारद गीत गुणा नारायण वर पट्टत्रीकृत श्रुतिवर पशुबलदा कृष्ण जय जगदीश हरे पून्दान भक्त प्रिया कृष्ण वृन्दावन रसिका प्रेमिक पावुक मण्डल भूषित पाद सरोजयुका कृष्ण जय जगदीश हरे जय जगदीश हरे कृष्ण जय जगदीश हरे जय गुरु मारुत मंदिर नायक दादा जय जगदीश हरे कृष्ण जय जगदीश हरे नारायण नारायण ओम सत्य नारायण नारायण ओम ओम सत्य नारायण नारायण ओम जय जगदीश हरे अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्वम् उत्थापितपद्मयोनि अनन्तभूमा मम रोगराशिं निरन्ति वादालय वासविष्णु अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्वम् उत्थापितपद्मयोनि अनन्तभूमा मम रोगराशिं निरन्ति वादालय वासविष्णु अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्वम् उत्थापितपद्मयोनि अनन्तभूमा मम रोगराशिं निरुन्ति वादालय वासविष्णु श्रीहरये नमः பொன்னு குருவாயூரப்பா சரணம் சோட்டானிகர பகவதி அம்மே சரணம் ஆனந்த சின்மயி சரணம் நாராயண அகில குரு பகவன் நமஸ்தே சர்வத்ர கோவிந்த நாம சங்கீர்த்தனம் கோவிந்தா கோவிந்தா